नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायात् समुद्रतः द्वितीयः श्लोकः अहमत्र पठामि। यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव, न ह्यसंन्यस्तसङ्कल्पो योगी भवति कश्चन। अतः श्लोकस्य पदच्छेदः। यः सन्न्यासम् इति प्राहुः योगं तं विद्धि पाण्डव, न हि असंन्यस्तसङ्कल्पः योगी भवति कश्चन। अथ अन्वयः। भो पाण्डव, यं सन्न्यासम् इति प्राहुः तं योगं विद्धि, हि असंन्यस्तसङ्कल्पः कश्चन योगी न भवति। अन्ते श्लोकस्य अस्य आशयश्च। भो पाण्डव, यं सन्न्यासम् इति वदति तं योगम् इति त्वं जानीथ। सङ्कल्पाद् अत्यजन् कश्चन कदापि योगिभावं न प्राप्नोति इति श्लोकस्य सारांशः। धन्यवादः।